नमो भगवते वासुदेवाय। अथ त्रयोदशोऽध्यायः। श्रीशुक उवाच साधु पृष्टं महाभाग त्वया भागवतोत्तम यन्नूतनयसीशस्य शृण्वन्नपि कथां मुहुः सतामयं सारभृतां निसर्गो यदर्थवाणी श्रुतिचेतसामपि प्रतिक्षणं नव्यवदच्युतस्य यत् स्त्रियां विटानामिव साधुवार्ता शृणुष्वावहितो राजन् नपि गुह्यं वदामि ते ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तथाघवदनान् मृत्यो रक्षित्वा वत्सपालकान् सरित्पुलिनमानीय भगवानिदमब्रवीत् अहोतिरम्यं पुलिनं वयस्याः स्वकेलिसम्पन्मृदुलाञ्छवालुकं स्फुटतसरोगन्धहृतालिपत्रिक ध्वनिप्रतिध्वानलसद्रुमाकुलम् अत्र भोक्तव्यमस्माभिर्दिवारूढं क्षुधार्दिताः वत्साः समीपेऽपः पीत्वा चरन्तु शनकैस्तृणं तथेति पाययित्वार्भा वत्सानारुध्य साद्वले मुक्त्वा सिक्यानि बुभुजुः समं भगवता मुदा कृष्णस्य विश्वक्पुरुराजिमण्डलैरभ्याननाः फुल्लदृशो व्रजार्भकाः सहोपविष्टा विपिने विरेजुश्छदा यथाम्भोरुहकर्णिकायाः केचित् पुष्पैर्दलैः केचित् पल्लवैरङ्कुरैः फलैः शिग्भिस्त्वग्भिर्दृशद्भिश्च बुभुजुः कृतभाजनाः सर्वे मिथो दर्शयन्तः स्वस्वभोज्यरुचिं पृथक् हसन्तो हासयन्तश्चाभ्यवजह्रुः सहेश्वराः बिभ्रद्वेणुं जठरपटयोः शृङ्गवेत्रे च कक्षे वामे पाणौ मसृणकवलं तत्फलान्यङ्गुलीषु तिष्ठन् मध्ये स्वपरिसुहृदो हासयन्नर्मभिः स्वैः स्वर्गे लोके मिषति बुभुजे यज्ञभुग्बालकेलिः भारतैवं वत्सपेषु भुञ्जानेष्वच्युतात्मसु वत्सास्त्वन्तर्वने दूरं विविशुस्तृणलोभिताः तान् दृष्ट्वा भयसन्त्रस्ता नूचे कृष्णोऽस्य भीभयं मित्राण्यासान्मा विरमते हानेष्ये वत्सकानहम् इत्युक्त्वा द्रिदरीकुञ्ज गह्वरेष्वात्मवत्सकान् विचिन्वन् भगवान् कृष्णः सपाणिकवलो ययौ अम्भोजन्मजनिस्तदन्तरगतो मायार्भकस्येषितुर्द्रष्टुं मञ्जुमहित्वमन्यदपि तद् वत्सानितो वत्सपान् नीत्वान्यत्र कुरूद्वहान्तरदधात् खेवस्थितो यः पुरा दृष्ट्वा घासुरमोक्षणं प्रभवतः प्राप्तः परं विस्मयं ततो वत्सान दृष्ट्वैत्य पुलिनेऽपि च वत्सपान् उभावपि वने कृष्णो विचिकाय समन्ततः क्वाप्यदृष्ट्वान्तर्विपिने वत्सान् पालांश्च विश्ववित् सर्वं विधिकृतं कृष्णः
सहसा वजगामः। ततः कृष्णो मुदं कर्तुं तन्मातॄणां च कस्य च उभयायितमात्मानं चक्रे विश्वकृदीश्वरः। यावद् वत्सपवत्सकाल्पकवपुर् यावत् कराङ्घ्र्यादिकं यावद् यष्टिविषाणवेणुदलसिग यावद् विभूषाम्बरं यावच्छीलगुणाभिधाकृतिवयो यावद् विहारादिकं सर्वं विष्णुमयं गिरोऽङ्गवदजः सर्वस्वरूपो बभौ। स्वयमात्मात्मगो वत्सान् प्रतिवार्यात्मवत्सपैः क्रीडन्नात्मविहारैश्च सर्वात्मा प्राविशद्व्रजम्। तत्तद्वत्सान् पृथङ् नीत्वा तत्तद्गोष्ठे निवेश्य सः तत्तदात्मा भवद् राजन्स्तत्तत्सदमप्रविष्टवान्। तन्मातरो वेणुरवत्वरोत्थिता उत्थाप्य दोर्भिः परिरभ्य निर्भरम्। स्नेहस्नुतस्तन्यपयः सुधासवं मत्वा परं ब्रह्मसुतानपाययन्। ततो नृपोन्मर्दनमज्जलेपना लङ्काररक्षातिलकासनादिभिः संलालितः स्वाचरितैः प्रहर्षयन् सायं गतो यामयमेन माधवः। गावस्ततो गोष्ठमुपेत्य सत्वरं हुङ्कारघोषैः परिहूतसङ्गतान् स्वकान् वत्सतरानपाययन् मुहुर्लिहन्त्यः स्रवदौधसंपयः। गोपीनां मातृतास्मिन् सर्वास्नेहर्धिकां विना पुरोवदास्वपि हरेस्तोकता मायया विना। व्रजौकसां स्वतोकेषु स्नेहवल्ल्याब्दमन्वहं शनैर्निःसीमबबृधे यथा कृष्णे त्वपूर्ववत्। इत्थमात्मात्मनात्मानं वत्सपालमिषेण सह पालयन् वत्सपो वर्षं चिक्रीडे वनगोष्ठयोः। एकदा चारयन् वत्सान् स रामो वनमाविशत्। पञ्चशासु त्रियामासु हायनापूरणीष्वजः ततो विदुराच्चरतो गावो वत्सानुपव्रजम्। गोवर्धनाद्रिशिरसि चरन्त्यो ददृशुस्तृणं दृष्ट्वाथ तत्स्नेहवशो स्मृतात्मा स गोव्रजोत्यात्मपदुर्गमार्गः। द्विपात् ककुदग्रीब उदास्यपुच्छो गाद्धुङ्कृतैराश्रुपयाजवेन समेत्य गावोधो वत्सान् वत्सवत्योऽप्यपाययन्। गिलन्त्यैव चाङ्गानि लिहन्त्यः स्वौधसंपयः। गोपास्तदरोधनायास मौघ्यलज्जोरुमन्युना दुर्गाध्वकृच्छ्रतोऽभ्येत्य गोवत्सैर्ददृशुः सुतान्। तदीक्षणोत्प्रेमरसाप्लुताशया जातानुरागागतमन्यवोर्भकान् उद्विह्य दोर्भिः परिरभ्य मूर्धनि घ्राणैरवापुः परमां मुदं ते। ततः प्रवयसो गोपास्तोकाश्लेषसु निर्वृताः कृच्छ्राच्छनैरपगतास्तदनुस्मृत्युदस्रवः। प्रजस्य रामः प्रेमर्धेर्वीक्ष्य उत्कण्ठ्यमनुक्षणं मुक्तस्तनेष्वपत्येष्वप्यहेतुविदचिन्तयत्।
किमेतदद्भुतमिव वासुदेवेऽखिलात्मनि व्रजस्य सात्मनस्तोके स्वपूर्वं प्रेम वर्धते केयं वा कुतायाता दैवी वा नार्युतासुरी प्रायो मायास्तु मे भर्तुर्नान्या मेऽपि विमोहिनी इति संचिन्त्य दासार्हो वत्सान् स वयसानपि सर्वानाचष्टवैकुण्ठं चक्षुषा वयुनेन सह नैते सुरेशा ऋषयो न चैते त्वमेव भासीषभिदाश्रयेऽपि सर्वं पृथक्त्वं निगमात् कथं वदेत्युक्तेन वृत्तं प्रभुना बलो वैत् तावदेत्यात्मभूरात्ममानेन त्रुट्यनेहसा पुरोवदब्धं क्रीडन्तं ददृशे सकलं हरिं यावन्तो गोकुले बालाः सवत्साः सर्व एव हि मायाशयेशयाना मे नाद्यापि पुनरुत्थिताः इत एतेऽत्र कुत्रत्या मन्मायामोहितेतरे तावन्त एव तत्राब्दं क्रीडन्तो विष्णुना समम् एवमेतेषु भेदेषु चिरं ध्यात्वा स आत्मभूः सत्याः के कतरेनेति ज्ञातुं नेष्टे कथञ्चन एवं सम्मोहयन् विष्णुं विमोहं विश्वमोहनं स्वयैव माययाजोऽपि स्वयमेव विमोहितः तम्यां तमोवन्नैहारं खद्योतार्चिरिवाहनि महतीतरमायैष्यं निहन्त्यात्मनि युञ्जतः तावत् सर्वे वत्सपालाः पश्यतोजस्य तत्क्षणात् व्यदृश्यन्त घनश्यामाः पीतकौशेयवाससः चतुर्भुजाः शङ्खचक्रगदाराजीवपाणयः किरीटिनः कुण्डलिनो हारिणो वनमालिनः श्रीवत्साङ्गददो रत्नकम्बुकङ्कणपाणयः नूपुरैः कटकैर्भाताः कटिसूत्राङ्गुलीयकैः आङ्घ्रिमस्तकमापूर्णास्तुलसीनवदामभिः कोमलैः सर्वगात्रेषु भूरि पुण्यवदर्पितैः चन्द्रिकाविशदस्मेरैः सारुणापाङ्गवीक्षितैः स्वकार्थानामिव रजः सत्त्वाभ्यां सृष्टिपालकाः आत्मादिस्तम्भपर्यन्तैर्मूर्तिमद्भिश्चराचरैः नृत्यगीताद्यनेकार्हैः पृथक् पृथगुपासिताः अणिमाद्यैर्महिमभिः रजाद्याभिर्विभूतिभिः चतुर्विंशतिभिस्तत्त्वैः परीता महदादिभिः कालस्वभावसंस्कारकामकर्मगुणादिभिः स्वमहिध्वस्तमहिभिर्मूर्तिमद्भिरुपासिताः सत्यज्ञानानन्तानन्दमात्रैकरसमूर्तयः अस्पृष्टभूरिमाहात्म्य अपि ह्युपनिषदृशाम् एवं सकृद्ददर्शाजः परब्रह्मात्मनोऽखिलान् यस्य भासा सर्वमिदं विभाति सचराचरं ततोऽति कुतुकोद्वृत्तस्तिमितैकादशेन्द्रियः तद्धाम्ना भूदजस्तूष्णीं पूर्देव्यन्तीव पुत्रिका इतीरेशे तर्के निजमहिमनि स्वप्रमितिके परत्राजातो तन्
निरसनमुखब्रह्मकमितौ अनीशेऽपि द्रष्टुं किमिदमिति वा मुह्यति सति चछादाजो ज्ञात्वा सपदि परमो जाजवनिकाम् ततोर्वाक्प्रतिलब्धाक्षः कः परेतवदुत्थितः कृच्छ्रादुन्मील्य वै दृष्टि राचष्टेदं सहात्मना सपद्येवाभितः पश्यन् दिशो पश्यत् पुरः स्थितं वृन्दावनं जनाजीव्य द्रुमाकीर्णं समाप्रियं यत्र नैसर्गदुर्वैराः सहासन्निर्मृगादयः मित्राणि वाजितावास द्रुतरुट्तर्षकादिकं तत्रोद्वहत पशुपवंशशिशुत्वनाट्यं ब्रह्माद्वयं परमनन्तमगाधबोधं वत्सान् सखीनि वपुरा परितो विचिन्व देकं सपाणिकवलं परमेष्ठ्यचष्ट दृष्ट्वा त्वरेण निजधोरणतोऽवतीर्य पृथिव्यां वपुः कनकदण्डमिवाभिपात्य स्पृष्ट्वा चतुर्मुकुटकोटिभिरङ्घ्रियुग्मं नत्वा मुदश्रुसुजलैरकृताभिषेकम् उत्थायोत्थाय कृष्णस्य चिरस्य पादयोः पतन् आस्ते महित्वं प्राग्दृष्टं स्मृत्वा स्मृत्वा पुनः पुनः शनैरथोत्थाय विमृज्यलोचने मुकुन्दमुद्वीक्ष्य विनम्रकन्धरः कृताञ्जलिः प्रस्रयवान् समाहितः सवे पथुर्गदगदयैलतेलया। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे त्रयोदशोऽध्यायः।